सामाजिक संचार संजाल पटलेषु सर्वाधिक चर्चितः साधारणः धृतश्वेत वस्त्रः कृशकायः विकीर्ण केशः सुदीर्घ कूर्चसमश्रुयुतः अयं जनः येन स्वीय लोकसभा निर्वाचने प्रचारोऽपि द्विचक्रिकायाम् आरुह्य विहितः ओडिशायाः बालासोरस्थाने सुदृढ जनाधारमवाप्य विशिष्टोऽयं सांसदः दिल्लीमागन्तुं स्वीयस्यूतं सज्जीकृतवान् श्री प्रताप चंद्र सारंगी मैं प्रताप चंद्र सारंगी चतुष्षष्टि वर्षीयः राजनीतेः संस्कृतेश्च पुरोधासौ यदा राष्ट्रपति भवनस्य भव्य प्रांगणे 650 क्रमे पदगोपनीयतायै शपथग्रहणार्थम् आहूतः तदा राष्ट्रपति भवनं करतलध्वनिना भृशं सुगुञ्जितम् ज्ञान कर्म योगयोः मणिकाञ्चन सन्निभः सात्विकतायाः सरलतायाः प्रतिमूर्तिः मनस्वी तेजस्वी ओजस्वी वर्चस्वी च श्री प्रताप चंद्र सारंगी वर्यः वर्तते अद्य अस्माकं वार्तावल्याः त्रिज्या प्रभागान्तर्गते विशिष्टातिथिः हार्दानि अभिनन्दनानि भवते लोकसभा निर्वाचनाय मान्य मान्य भवता बृहन्निर्वाचनिकं समरांगणं विजित्य ऐतिह्यं रचितं घनघोर घर्मे अपि द्विचक्रिकया एव ओडिशायां प्रचारः कृतः भवता कीदृश अनुभव आसीत् भवतः निर्वाचन समरस्य राजनीतो अवतरणार्थं च कस्मात् प्रेरणा लब्धा तत्र श्रीमता अहं राष्ट्रीय स्वयंसेवक संघस्य जिला कार्यवाहरूपेण वर्षाधिककालं कार्यं कृतवान् परन्तु राजनीति प्रति मम अरुचि कारणतः अहं भागं न नीतवान् कारसेवा कारणतः अहं राजनीति मध्ये आगतवान् इदानीं समराङ्गण इति अहं न चिन्तयामि परन्तु राजनीति राष्ट्रसेवानिमित्तम् एकं सर्वोत्कृष्टं माध्यम इति विचिन्त्य अहं राजनीति मध्ये प्रविष्टवान् द्विचक्रेण गतवान् इति कापि विशिष्ट अनुभूतिः न अनुभवामि अहं चिन्तयामि राजनेतारः भवन्तु राष्ट्रपतिः भवन्तु सर्वे एव मानवः प्रथमतया वयं मनुष्यः केवलदीनजनानां कृते द्विचक्र अस्माकं कृते व्योमयानं अहं न चिन्तयामि आवश्यकता कारणतः व्योमयानं व्यवहारं कर्तुं पारयामि परन्तु सामान्यजीवने द्विचक्रचालनं अत्यन्त मधुरप्रेरणादायक अनुभूतिः भवति इदानीम् अस्माकं विश्वस्य सर्वश्रेष्ठ सर्वबृहत्तमगणतन्त्रस्य पावनमन्दिरे प्रविश्य अहम् अत्यन्तम् आनन्दम् अनुभवामि यद्यपि मम मनसि क्षमता विनष्टा न जाता परन्तु अहम् अनुभवामि यस्मिन् पावनगृहे एकदा अस्माकं सर्वश्रेष्ठराजनेतारः राष्ट्रनेतारः यथा पण्डितनेहरू लालबहादुरशास्त्री डाक्टर् श्यामाप्रसादमुखर्जी श्रीराजगोपालाचारी तथैव अटलबिहारीवाजपेयी इत्यादयः मूर्धन्यराजनेतारः उपविश्य विधानप्रणयनं कृतवान् राष्ट्रस्य सुरक्षाविकासनिमित्तं विविध कार्यक्रमं कृतवान् तस्मिन् पवित्रगृहे प्रविश्य अहम् अत्यन्तम् आनन्दम् अनुभवामि सर्वेषां कृते अहं कृतज्ञताप्रदानं करिष्यामि मान्यमान्य भवद्भिः आदिवासीबाहुल्यक्षेत्रे जनकल्याणकार्येषु संस्कृतभाषा एव किमर्थं प्रचिता गिरिवनवासीजनानां कल्याणाय संस्कृतभाषा कथं लाभदायिका सेत्स्यति भारतस्य प्राणः भवति संस्कृतभाषा भारतविश्वस्य प्राणः भारतस्य आत्मा भवति संस्कृतभाषा अतः संस्कृतं भवति विश्ववाणी वास्तविकतया न केवलं भारतस्य समग्रविश्वस्य भाषाणां जननी भवति अस्माकं संस्कृतभाषा संस्कृतभाषा एकलालित्यमयी सङ्गीतमयी विज्ञानसम्मता भाषा संस्कृतस्य प्रचारप्रसारमाध्यमेन हि भारतस्य पुनरभ्युत्थानं भविष्यति संस्कृतस्य निरादरकारणात् अस्माकं राष्ट्रस्य अधोगति भवति स्वामिविवेकानन्दसगर्वेन कथितवान् संस्कृत इस् प्रेस्टीज् इन् इण्डिया अस्माकं वेदवेदान्तादि सकलशास्त्र अस्माकं पुराणादि श्रुतयः सर्वमेव संस्कृतेन विरचितानि महाभारतं रामायणं श्रीमद्भगवद्गीता दर्शनशास्त्रं सर्वमेव संस्कृतेन किं तानि सर्वाणि परित्यज्य भारतस्य गौरवस्य कल्पना वयं कर्तुं पारयामः वा न कर्तुं पारयामः संस्कृतस्य समान्तरं कथं भविष्यति इति अस्माकं ध्येयं भवतु वनवासीजनानां कृते मम विचारः आगच्छति कि संस्कृतं केवलं ब्राह्मणस्य भाषा एतद् भ्रमः समग्रदेशे प्रचलितः सन्ति परन्तु अहं परीक्षां कृतवान् वनवासीजनाः अपि सम्यक् रूपेण संस्कृतं कथितुं पारयन्ति अस्माकं वेदस्य सङ्कलनं कृतवान् भगवान् व्यासदेवेन वेदश्रुतिरूपेण इतः पूर्वं प्रचलितमासीत् ऋषयः मन्त्रद्रष्टारं न तु वेदस्य कारणं न कश्चित् वेदकर्तारं वेदस्मर्ता चतुर्मुखं व्यासदेव केवलं
लिपिमाध्यमेन देवनागरी लिपिमाध्यमेन सङ्कलनं कृतवान् व्यासदेव वेदस्य वेदानां रचयिता न भवति व्यासदेवस्य माता भवति धीवरकन्या धीवरकन्या भवति वनवासी बालिका अतः वेदोपरि ब्राह्मणानां यथा अधिकारं वर्तते तथैव वनवासीजनानामपि अधिकारं वर्तते मम क्षेत्रतः बालेश्वरजिल्लातः सम्भवतः एकशतपर्यन्तं छात्राः प्रेषितवान् भिन्न भिन्न संस्कृत विश्वविद्यालये यथा तिरुपति राष्ट्रीय संस्कृत संस्थानं प्रति ते सम्यक् रूपेण संस्कृतं वदन्ति घण्टाद्वयम् अनर्गलतया भाषणं दातुं पारयन्ति अनावृतम् अवश्यम् इदं गोविन्दस्वरेण नामक एकः बालकः इदानीं रिसर्च् करोति तत्र तिरुपति मध्ये सः सम्यक् रूपेण संस्कृतस्य भाषणम् अनर्गलतया दातुं पारयन्ति पुनः तत्रैव बि एड् क्लास् मध्ये शिक्षकरूपेण कार्यं करोति शोभनम् अत्यन्तदरिद्रबालकः तथैव बहु बालकबालिका अहं प्रेषितवान् धनव्ययं कृत्वा अपि मम मनसि आनन्दम् आगच्छति यदा ते आगत्य ग्रामे संस्कृतशिबिराणि चालयन्ति बहु आनन्दम् अनुभवति इदानीम् अस्माकं शिबिरं चलति लोकभाषा अमृतवाणी सेवाप्रतिष्ठानं पक्षतः दशदिनात्मकसंस्कृतसम्भाषणशिबिरं प्रचलति महोदय भवान् द्विचक्रिकाद्वारा एव गृहं गृहं संस्कृतभाषायाः वैभवं प्रचारयति इदं सर्वं कथं प्रारब्धं संस्कृतविषये मम आनुष्ठानिकशिक्षा एकप्रकारेण नास्ति केवल अभ्यासरूपेण यत्किञ्चित् नियमिताभ्यासरूपेण नियमित अभ्यासः तु न भवति राजनैतिकव्यस्तता कारणतः परन्तु अहं सम्यक् रूपेण अनुभवामि संस्कृतस्य विना भारतस्य उद्धारं न भविष्यति संस्कृतम् इदानीं सर्वाधिकविज्ञानसम्मता भाषा सर्वाधिकनमनीयभाषा अहं संस्कृत प्लस् टु मध्ये एम् एल् रूपेण बहु प्रचेष्टां कृत्वा संस्कृतम् एम् एल् रूपेण अस्माकं सर्वकारस्य उपरि चापप्रयोगं कृत्वा स्वीकृतवन्तः अतः संस्कृतमाध्यमेन हि भारतस्य पुनरुद्धारः भविष्यति संस्कृतसाहित्ये समस्तमूल्यबोधमस्ति तथा माताभूमिं पत्रं पृथिव्या भवतु मातृभूमिं प्रति भक्ति जननी जन्ममिच्च स्वर्गादपि गरेसि अथर्ववेदे उल्लिखितं पिता धर्म पिता स्वर्ग पिता हि परमं तप यत् सर्वं आचार्यदेवो मातृदेवो पितृदेवो अतिथिदेवो आचार्यदेवो सर्वमेव मूल्यबोधस्य भण्डारः भवति संस्कृतभाषा उपनिषदि एव आम् वसुधैव कुटुम्बकम् आदर्शमपि संस्कृतभाषातः आगच्छति महाभागो आध्यात्मिकसाधनाये सदैव एकस्य गुरोः अनिवार्यता भवति भवता श्रीरामकृष्णमठे सन्यासी भवितुम् अपि समीहा प्रकटिता आसीत् सः प्रसङ्गः अस्माकं दर्शकानां जिज्ञासा शमनाय प्रतिपाद्यताम् अहम् एकदा रामकृष्णमिशनस्य एकः सन्यासी स्वामी प्रदीप्तानन्दस्य प्रेरणायाः सन्यासी भवितुम् इच्छा कृतवान् राधाकमलदासमहोदय अस्माकं रामकृष्णभक्तसङ्घस्य सञ्चालकः रामकृष्णशारदाभक्तस्य सञ्चालकः तस्मिन् तस्य सह मे अहं गतवान् वैलुड् मठं प्रति स्वामी आत्मस्थानन्दमहोदयानां कृते अहं निवेदनं कृतवान् अहं सन्यासी भवितुम् इच्छामि सः कथितवान् कृपया भवतः उद्योगस्य नौकरीस्य त्यागपत्रं दत्त्वा आगच्छतु बालेश्वरे मिलतु अहम् आगत्य मिलितवान् स्वामीजी महोदयेन पृष्टवान् एकं बायोडाटा प्रदानार्थम् अहं दत्तवान् सः कथयति भवतः मातुः सेवा कः करिष्यति भवतः गृहे कोऽपि अस्ति वा अहं कृतवान् मम कनिष्ठभ्राता अस्ति परन्तु सः गृहे न तिष्ठति अस्माकं सः अपि वार्तालापः नास्ति प्रचण्डविवादमस्ति सः बहिर्तिष्ठति सः सेवा करिष्यति वा अहं कृतवान् न हि न करिष्यति तर्हि कः करिष्यति अहं कृतवान् परमेश्वरस्य कृपया सर्वमेवं भविष्यति सः कथितवान् नै नै व्यावहारिकः भवति परमेश्वरस्य कृपया भविष्यति इति कथित्वा यदि एवं सन्यासी भविष्यति तर्हि कर्तव्यस्य पालने अवहेला भविष्यति एतद् भविष्यति पापम् अतः गच्छतु गृहं प्रति यदि मातुः निधनानन्तरम् आगन्तुं पारयति तदा वयसः अतिक्रमः भविष्यति अतः आगतवान् तर्हि मातुसेवा परमं सुखम् अवश्यम् महाभागो संस्कृतभाषां वैश्विकपटले प्रतिष्ठापयितुं सम्प्रति भवतः आगामियोजनाः काः भविष्यन्ति मम एकं सङ्घटनमस्ति अमृतवाणी सेवा प्रतिष्ठानं तस्मिन् सङ्घटनमाध्यमेन इदानीं समग्रे देशे विशेषतः ओडिशा पश्चिमबङ्ग गुजरात् इत्यादयः पुनः विदेशे अपि जर्मन् इत्यादि देशे अस्माकं सङ्घटनमाध्यमेन संस्कृतस्य प्रचारः भवति सम्भाषणमाध्यमेन अस्माकम् एकम् अनुष्ठानमस्ति अमृतवाणी गुरुकुल पण्डित वेद गोपालचन्द्र वेद ज्योतिर्विज्ञानविद्यापीठ तत्रैव आवासिकनिःशुल्केन प्रायः चत्वारिंशत् छात्रात् स्थित्वा
वेदानाम् अध्ययनं कुर्वन्ति एकः आवासिक एकः संस्कृतमाध्यमविद्यालयः अपि अस्ति एकः शोधसंस्थानम् अस्ति पुस्तकागारम् अस्ति एकः प्रकाशनविभागः अस्ति उत्कलप्रदेशे एव उत्कलप्रदेशे मम ग्रामस्य समीपे परन्तु अस्मिन् संस्थायाः परिवर्धननिमित्तम् इदानीं मम राजनैतिकसामर्थ्यस्य विनियोगं करिष्यामि अवश्यं तर्हि किञ्चित् वैश्विकपटले किञ्चित् वैश्विकपटले अवश्यम् अहं चिन्तयामि ग्रामे ग्रामे वने वा विपिने गृहे गृहे नगरे सर्वत्र संस्कृतगङ्गायाः प्रवाहः भवतु तदर्थम् अहमेक योजनां कृत्वा प्रयासं करिष्यामि ईश्वरेच्छया दायित्वं मिलति तस्य सदुपयोगम् अवश्यं करिष्यामि मान्यमहोदयो डी डी न्यूज इति वार्तावाहिन्यै समयप्रदानाय भवते नैके धन्यवादाः नमस्कारः